जयतुङ्गे मातः। शृङ्गेरी जगद्गुरु श्री चन्द्रशेखर भारती महास्वामिभिः विरचितः तुङ्गास्तवः। किं वर्णयामि तव देवि महत्त्वमम्बा, यद्वेदगीतमहिमापि सुरस्रवन्ती। सङ्गं स्वयं वितनुते कटके समेत्य, साकं त्वया वसति मासमपीह तुङ्गे। यो मानवस्तव जले स्नपनं विधत्ते, किं भाग्यमस्य कथयामि मलघ्नितुङ्गे। मद्रूपमेतु मनुजोऽयमिति प्रवादं, विष्णुईश्वरौ कुरुत आदिविनाशशून्यम्। दुःखसम्भिन्नसुखदा देवास्तिष्ठन्तु भूरिशः, दुःखासम्भिन्नसुखदां तुङ्गभद्रां नमाम्यहम्। भक्तजनप्रसृतेयं करुणाधारा विभाति तुङ्गायाः। स्रोतो रूपं दधती स्नातृजनानां समस्तपापहरा। मज्जले स्नपनकर्तृनराणां तुङ्गभद्रमनिशं करवाणि। सूचनाय भवती करुणार्द्रे, तादृशं किल दधात्यभिधानम्। तुङ्गे शुभदतरङ्गे मकरतुरङ्गे क्षिनिर्जितकुरङ्गे। शृङ्गेरीपुररङ्गे कचधुतभृङ्गे रमस्व हृद्रङ्गे। धिग्लोचने परमसुन्दरतुङ्गभद्रा, सन्दर्शनेन रहिते रसनाञ्च तां धिक्। या स्वादयेन्न किटिजन्मपयस्तथात्र, न स्नाति योऽस्य मनुजस्य धिगस्तु जन्म। त्वदीयं तुङ्गेऽम्भो बहुमधुरिमाढ्यं ह्यमृतवत्, ततः सर्वं जात्या जलममृतशब्दप्रगदितम्। त्वदन्यासामम्भः प्रकटसरितां यद्विषनिभं, ततः सर्वं जात्या विषमिति च शब्देन गदितम्।